सत्यो जातं सत्यो जाताय वै नमो नमः सत्यो जातं सत्यो जाताय वै नमो नमः भवे भवे नाति भवे भव स्व माम् भूद्भवाय नमः सत्योजातं प्रभ्यामि सत्योजाताय वै नमो नमः भवे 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 भव स्व माम् ूद्भवाय नमः सत्यो जातं प्रपच्यामि सत्यो जाताय वै नमो नमः सत्योजातं सत्यो, सत्यो जाताय वै नमो नमः भवे भवे नातिभवे भव स्व माम् भवोद्भवाय नमः देवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नम कलविकरणाय नमो बलाय नमो बलविकरणाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः वामदेवाय नमो ज्येष्ठाय नम श्रेष्ठाय नमः रुद्राय नम कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमो सर्वभूतदमनाय ನಮೋ ಮನೋನ್ಮನ ಅಘೋರಮೂರ್ತಿ ಅಗೋರೆಭ್ಯೋತಗೋಭ್ಯೋ ಸರ್ವೇಭ್ಯೋ ನಮಸ್ತೆ ಅಸ್ತು रुद्ररूपेभ्यः अगोरेभ्योतगोरेभ्योऽघोरगोरदरेभ्यः अगोरेभ्योतगोरेभ्यो अगोरगोरदरेभ्यः सर्वदर्व सर्वेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय तत्पुरुषाय विद्महे महादेवाय धीमही तन्नो रुद्रप्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमही तन्नो रुद्रप्रचोदयात् ईशानस्सर्वविद्यानाम् ईश्वरस्सर्वभूतानां ब्रह्माधिपति ब्रह्मणोधिपति ब्रह्मा शिवो मे अस्तु सदाशिवो ईशानः सर्वविद्यानां ईश्वरस्सर्वभूतानां ब्रह्मातिपति ब्रह्मणोतिपति ब्रह्मा शिवो मे अस्तु स एव सदाशिवू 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 नौ कनक्ट् वित् सदा शिव जातं प्रवत्यामि सत्यो सत्योजाताय वै नमो नमः भवे भवे नातिभवे भव स्व भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नम श्रेष्ठाय नमो कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय मनोन्मनाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अकोरेभ्योतगोरेभ्यो घोरगोरतरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् अघोरेभ्योतघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहे तन्नो रुद्रप्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मातिपति ब्रह्मणोतिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो ओ शृणुत ब्राह्मणाः सर्वे गुह्याद्गुह्यतरम् परम् अस्ति मेरोर् उदक्बाघे महाकैलासपर्वतः साम्बस्य सगुणस्यायं स भक्तस्येन्तुमौलिनः संवासेयोजनानाञ्च योजनानाञ्च विंशत्कोटिप्रायदः दौहद्यमेतत् विगुणम् असय ज्ञेयं द्विजोत्तमः नवरत्नमयं तस्य मध्ये शिगरमुत्तमम् तत्रालयं महेशस्य नानारत्नविचित्रितम् प्रकारको पुराट्टाल बलबीभिर्विराजितम् तदा सिंहासने तत्र महान् शम्बुः सदा शिवः प्रबुल्लः पञ्चविंशन्मुखज्वलः पञ्चविंशन्मुखज्ज्वलः पञ्चाशत्करमण्डितः प्रबुल्लरक्ताम्बुजाट्ट श्रीनाभ्यां श्रीयुगपाज्वलः विचित्ररत्नकसितः अनेहकोटि अनेहकोटिसूर्यापः परमानन्दविग्रहः अप्राक्तकृदतनुः श्रीमान् लक्ष्यलक्षणवर्जितः यतो वाचो निवर्तन्ते अप्राप्य मनसा सह गङ्गाश्रयजटाचूटचन्द्ररेखाविभूषितः भस्मोद्दूलितसर्वाङ्ग्यालयज्ञो बितावीदवान् कपालमालादारी च व्याक्रचर्माम्बरावृतः प्रतिवक्त्रं द्रिनयनः भक्तसर्वार्थसिद्धिदः प्रसार्यदक्षिणम् पादम् कुञ्जयित्वेदरम्बदम् अभयं चक्रचूलचङ् शूले च डङ्गबाणौ गताम्बचे कट्कतोमरसक्तिशक्तिश्च परशु सुप्रासपञ्चपान् सुरिकाम् ध्वजदण्डकौ वज्रकुण्डासितं श्र ग्रहं जप्पिण्डिपालकम् पञ्चविंशतिभिर्हस्तैः तदा नो दक्षिणैश्चुबैः वरसावौ मृगं शङ्खं केडपाशवपरश्वतान् मुत्करं डमरुङ्गण्डां रुद्रवीणाञ्च पुस्तकं कपालमुण्डकट्वाङ्गशुण्डीपरिदानभिः पालम्बट्टसंवेत्रं कमण्डलूहुदासनौ कर्तरीं मुसलम्बिच्छं पिप्रत्वामैस्तथाकरैः महान् सदाशिवस्योऽयम् राजाते तत्र पर्वती ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम्